निकले प्रेम प्रवाह की जय हो। गुरुदेवों की अमर शक्ति से निकले प्रेम प्रवाह की जय हो। किरातार्जुनीयस्य द्वितीयसर्गे वयम् इदानीं भीमस्य वचनं सर्वं श्रुतवन्तः। इतः परम् अस्ति युधिष्ठिरः भीमस्य कोपः आगतः अस्ति इति जानाति। यदा कोपः भवति तदा तस्य सान्त्वनं करणीयमस्ति। सान्त्वनं करणीयं चेत् तम् आहूय बुद्धिम् उपदिशति चेत् भवान् एवं करोति, भवान् एवं वदति, एतत् समीचीनं न। किञ्चित् जानातु कथं वक्तव्यम्, अहं ज्येष्ठः अस्मि, मम पुरतः कथं व्यवहारः करणीयः इत्यादि जानातु इति यदि उपदेशं करोति तस्य कोपः इतोपि अधिकः भवति। स्वस्य कोपः न, इदानीं भीमं यदि तथा उपदिशति तर्हि कस्यापि कुपितस्य जनस्य यदि पुनः अपि उपदेशः क्रियते तर्हि कोपः अधिकः भवति। तर्हि किं करणीयम् इति चेत् युधिष्ठिरः तस्य श्लाघनं करोति। यदि श्लाघनं करोति तदा कोपः किञ्चित् न्यूनः भवति। एकैकश्लाघनमपि श्रुत्वा अपि सः सत्यम् अहम् एवमेव अस्मि इति चिन्तयन् तस्य कोपं विस्मरति। तस्मात् युधिष्ठिरः इदानीम् उपायं चिन्तयति। तस्मात् युधिष्ठिरः इदानीं भीमं श्लाघते। अस्तु इति दर्शितविक्रियं नाम इति दर्शितविक्रियं सुतं मरुतः कोपपरीतमानसम् उपसान्त्वयितुं महीपतिः विरदं दुष्टमिमोपचक्रमे इति दर्शितविक्रियं सुतं मरुतः कोपपरीतमानसम् उपसान्त्वयितुं महीपतिः द्विरदं दुष्टम् इव उपचक्रमे। इदानीं कोपयुक्तः अस्ति भीमः, तं सान्त्वयितुं सः आरब्धवान् इति तात्पर्यम्। इति दर्शितविक्रियं मरुतः सुतम्। एवं दर्शितविक्रियं विकारं दर्शितवान्, मनसः विकारं दर्शितवान्। विकारः नाम कोपः। अतः मनसः विकारं दर्शितवान् मरुतः सुतः, वायुपुत्रः भीमः नाम। अतः इति दर्शितविक्रियं मरुतः सुतं। मरुतः सुतः अस्ति। पुनः अपि एकं विशेषणम् अस्ति, कोपपरीतमानसम्, कोपयुक्तमानसम्। कुपितः अस्ति सः, कुपितम् इत्यर्थः। तं उपसान्त्वयितुं, सान्त्वनं कर्तुं, समाधानं कर्तुम् उपसान्त्वयितुं महीपतिः युधिष्ठिरः दुष्टं द्विरदम् इव उपचक्रमे। दुष्टं द्विरदम् इव सान्त्वयितुम् उपचक्रमे। दुष्टः इदानीं द्विरदः अस्ति। द्विरदः गजः।
गजः कीदृशः अस्ति पुनः? एषः दुष्टः अस्ति। तत्रापि द्विरदः किं नियन्त्रणमेव कष्टं। तत्रापि दुष्टः अस्ति एषः। दुष्टं द्विरदं यथा सान्त्वनं कृत्वा सान्त्वयति, सान्त्वनं कृत्वा तं नियन्त्रयति, तद्वत् मरुतः सुतं वायुपुत्रं भीमं, तत्रापि सः कीदृशः अस्ति? कोपपरीतमानसम्, अत्यन्तं कुपितः अस्ति। कुपितं भीमसेनं सः उपसान्त्वयितुम् उपचक्रमे आरब्धवान्। लिट्लकारः आत्मनेपद। उपचक्रमे आरब्धवान्। कोपपरीतं कोपयुक्तमानसं। मनः एव मानसं, मनसः भावः मानसं। मनः कोपेन युक्तम् अस्ति। मनः कोपेन युक्तम् अस्ति, तस्मात् मनसः भावः मानसं न वा? मनः एव मानसं। कोपपरीतमानसं, कुपितं। विकारं दर्शितवान्, विक्रियं दर्शित, तत्रापि दर्शितविक्रियं विकारः प्रदर्शितम् इत्यर्थः, प्रकटितं। सत्यं, भीमसेनस्य विशेषणानि। मरुतः सुतम् इत्युक्तं किल, इति एवं प्रकारेण अन्वयं वदन्ति अस्मि। इति एवं प्रकारेण दर्शितविक्रियं कोपपरीतमानसं मरुतः सुतम् एवं प्रकारेण प्रकटितविकारम् कोपपरीतमानसं कुपितं मरुतः सुतं वायुपुत्रं। मरुतौ मरुतः, षष्ठी विभक्ति एकवचनं मरुतः। मरुतः सुतं भीमसेनं महीपतिः युधिष्ठिरः दुष्टं द्विरदम् इव उपसान्त्वयितुम् उपचक्रमे। ज्ञायते? अग्रे गच्छामः। कांश्चन श्लोकान् एव पाठयित्वा विरमामि। प्रायः सर्वे श्लोकाः न पाठ्यन्ते कदाचित्। अस्तु। अपवर्जितविप्लवे शुचौ, अपवर्जित भवेत्। तत्र मुद्रणदोषः अस्ति, उपन अप। अपवर्जितविप्लवे शुचौ हृदयग्राहिणि मङ्गलास्पदे विमला तव विस्तरे गिरां मदिरादर्श इवाभिदृश्यते। अत्र वदन्नस्ति भवतः मतिः यथा दर्पणे मुखं पश्यति, दर्पणे यदा मुखं पश्यति स्वच्छम् अस्ति चेत् अस्माकं मुखमपि स्वच्छमेव दृश्यते। तद्वत् भवतः मतिः विमला अस्ति, तस्मात् एव भवतः या मतिः अस्ति स्पष्टतया दृश्यते, आदर्श इव अभिदृश्यते। आदर्शः नाम दर्पणः। पदविभागं करोमि। अपवर्जितविप्लवे शुचौ हृदयग्राहिणि मङ्गलास्पदे विमला तव विस्तरे गिरां मतिः आदर्शः इव अभिदृश्यते।
अपवर्जितविप्लवे शुचौ। अपवर्जितविप्लवे यस्य मलः अस्ति अथवा मलम् अस्ति तस्य निष्कासनं करोति। अपवर्जित दूरीकृत निष्कासनम् अपवर्जित दूरीकृतविप्लवे शुचौ। तत्र विप्लवे मलं यदि दूरीकरोति सर्वमपि विस्तरे तव मतिः। तत्र वस्तुतः सर्वमपि सर्वे शब्दाः सप्तमी विभक्तौ अस्ति। सर्वे सप्तमी विभक्तौ सन्ति। पश्यन्तु, अपवर्जितविप्लवे शुचौ हृदयग्राहिणी मङ्गलास्पदे विस्तरे तव विमलामतिः आदर्श इव अभिदृश्यते। न सति सप्तमी न, सप्तमी विभक्तौ सन्ति। तव गिरां विस्तरे तव गिरां मतिः, गिरां मतिः। गिरां गिरा न मतिः इति शब्दः अस्ति तत्र। गिरां वचनानां अस्तु। इदानीम् अपवर्जितविप्लवे यदि सम्यक् मलं संक्रमितम् अस्ति तस्य अपवर्जितं करोति, दूरं करोति। तत्र आदर्शे इव, आदर्शः अस्ति किल, आदर्शः दर्पणे, दर्पणे यदि मलम् अस्ति तर्हि सम्यक् न दृश्यते। अतः अपवर्जितविप्लवे दूरीकृतमले शुचौ, शुचौ शुभ्रे हृदयग्राहिणी, हृदयग्राहिणी हृदयम् गृह्णाति, आगृह्णाति, आकर्षति। हृदयग्राहिणी मङ्गलास्पदे, हृदयग्राहिणी मनोहरे सुन्दरे, मङ्गलास्पदे मङ्गलास्पदे तव गिरां, मङ्गलास्पदे तव गिरां गिरां सप्तमी न, गिरां षष्ठी विभक्ति बहुवचनं। तव गिरां विस्तरे, अत्र विस्तरे इत्यस्य सर्वे शब्दाः विशेषणत्वेन सप्तमी विभक्ति। विस्तरे नाम वाक् प्रपञ्चे। विस्तरे वाक् प्रपञ्चे तव गिरां विस्तरे विमलामतिः, शुद्धामतिः, निर्मलामतिः, शुभ्रामतिः आदर्शः इव अभिदृश्यते। भवतः वाक् प्रपञ्चः कथमस्ति इति चेत् अपवर्जितविप्लवः अस्ति, दूरीकृतमलम् अस्ति। पुनः शुचि, शुचियुक्तः अस्ति, शुभ्रः अस्ति। यद् वक्तव्यं तद् सः मनसि मलं स्थापयित्वा अथवा अन्यत् चिन्तनं कृत्वा न वदति, अत्यन्तं स्पष्टं समीचीनतया वदति। अतः शुचिः अस्ति, हृदयग्राही अस्ति। भवतः वाक् प्रपञ्चः कथमस्ति? हृदयग्राही अस्ति, मङ्गलास्पदः अस्ति, शुभकरः अस्ति। अतः अत्र सर्वत्र विस्तरे इति उक्तं किल, अतः सर्वमपि तत्र सप्तमी विभक्तौ। अपवर्जितविप्लवे शुचौ हृदयग्राहिणी मङ्गलास्पदे
तव गिरां विस्तरे, तव गिरां वचनानां विस्तरे वाक् प्रपञ्चे विमला मतिः अथवा तव विमला मतिः अपि शक्यते। तव कीदृशा मतिः, कीदृशी मतिः? विमला मतिः, शुभ्रा मतिः, शुभ्रा बुद्धिः आदर्शः इव अभिदृश्यते। आदर्शे यति इदानीं कविः एवं करोति यत्र आदर्शः अपि यदि मलिनयुक्तः अस्ति स्पष्टतया न ज्ञायते। एवमेव एतस्य भीमसेनस्य बुद्धिः अपि अत्यन्तं विमला अस्ति। तस्मादेव आदर्शः इव अभिदृश्यते, स्पष्टगोचरः भवति इति कविः वर्णयति। पुनः एकवारं अन्वयं वदामि। अपवर्जितविप्लवे शुचौ हृदयग्राहिणि मङ्गलास्पदे गिरां विस्तरे तव विमला मतिः आदर्शः इव अभिदृश्यते। ज्ञायते वा? अभिदृश्यते, दृश्यते इति अर्थः, केवलं ज्ञायते। अभीति उपसर्गः। अग्रे गच्छामि। इदानीं भवतः मतिः कथमस्ति इत्युक्ते अत्यन्तं शुद्धा मतिः अस्ति इति वर्णनं कृतवान्। इदानीं किञ्चित् कोपः न्यूनः अभवत्। पुनः अग्रे वदति स्फुटतानपदैरपाकृता न च न स्वीकृतमर्थगौरवम् रचिता पृथगर्थता गिराम् न च सामर्थ्यमपोहितं क्वचित्। स्फुटता न पदैः अपकृता न च अपाकृता न च न स्वीकृतम् अर्थगौरवं रचिता पृथगर्थता गिरां न च सामर्थ्यम् अपोहितं क्वचित्। भवतः पदैः स्फुटता न अपाकृता। भवान् यानि यानि वाक्यानि उक्तवान् इदानीं तत्र सर्वत्र या स्फुटता अस्ति, स्फुटता स्पष्टं कथयति, स्पष्टं कथयति, यद् वक्तव्यं तदेव वदति। स्फुटता न अपाकृता, न दूरीकृता। अपाकृता दूरीकृता, न त्यक्ता। अर्थगौरवं न स्वीकृतम्, अर्थगौरवं न स्वीकृतम् इति न, पुनः न द्विवारमस्ति, पश्यतु। न च न स्वीकृतम् अर्थगौरवम्, अर्थगौरवं न स्वीकृतम् इति न, इत्युक्ते स्वीकृतम् इत्यर्थः। अर्थगौरवम् इत्युक्ते किम्? अर्थभूयस्त्वम्। अर्थगौरवमपि स्वीकृतम्। तथैव पृथगर्थता न रचिता, गिरां पृथगर्थता न रचिता। गिरां वचनानां पदानां पृथग अर्थता, भिन्न भिन्न अर्थता न रचिता। एतस्य शब्दस्य एवम् अर्थः, एतस्य शब्दस्य एवम् अर्थः इति पृथक् पृथक् अर्थता अथवा भिन्नार्थता न कल्पिता। पृथगर्थता नाम अत्र भिन्न अर्थता न रचिता। एवमेव तर्हि भिन्नार्थता न कल्पिता इत्यादि अस्ति चेत् तर्हि क्वचित् सामर्थ्यं न अपोहितं। किन्तु वाक्यानां पदानां सामर्थ्यमस्ति किल, सामर्थ्यमपि न दूरीकृतं न अपोहितं।
अपोहितं अप इति उपसर्गः अपऊहितं त्यक्तं नष्टं न त्यक्तं न वर्जितं न दूरीकृतम् अतः एतस्य अन्वयः सुलभः अस्ति वदन्तु पदैः पदैः स्फुटता न अपाकृता न स्वीकृतम् अर्थगौरवं न अथवा न च न स्वीकृतम् अर्थगौरवं न स्वीकृतम् पृथक् गिरां पृथगर्थता न रचिता क्वचित् क्वचित् कुत्रचित् सामर्थ्यम् अपि न अपोहितम् द्वितीया पंक्ति गिरां पृथगर्थता न रचिता क्वचित् कुत्रचित् सामर्थ्यं न अपोहितं न दूरीकृतं न वर्जितं ज्ञायते स्फुटता स्पष्टता स्फुटं वदति स्पष्टं वदति यदा उच्चारणं करोति तत्रापि किञ्चिदपि जिह्वायाः लग्नता वा अथवा किमपि न भवति स्पष्टं वदति यद् वक्तव्यं तद् साक्षात् वदति स्फुटं वदति इत्यर्थः अन्वयः ज्ञातः अग्रे गच्छामः उपपत्तिरुदाहृता बलात् नास्ति वा अस्तु सहसा सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदम् ऋणते हि विमृश्यकारिणम् गुणलुब्धा स्वयमेव सम्पदः एतद् सूक्तिरूपेण भवन्तः पठितवन्तः स्युः न वा सहसा विदधीत न क्रियां पठितवन्तः वा कुत्रापि प्रायः सर्वत्रापि बहुषु काव्येषु एषा पङ्क्तिः सूक्तिरूपेण अस्ति सहसा विदधीत न क्रियां क्रियां सहसा न विदधीत क्रियां कार्यं सहसा अनुक्षणं तत्क्षणं झटिति सपदि न विदधीत न करणीयं लोट्लकार मध्यमपुरुष बहुवचनं रूपं विदधीत यूयं न विदधीत किमर्थम् इति चेत् आपदाम् अविवेकः आपदां परमं पदम् किमर्थं तत्क्षणं कार्यं न करणीयम् अविवेकः विचारम् अकृत्वा यदि कार्यं करोति यः अविवेकः अस्ति आपदां कष्टानां परमं पदं श्रेष्ठं स्थानं भवति परमं पदं सहसा क्रियां न विदधीत अविवेकः परम आपदां परमं पदं ज्ञायते वा गुणलुब्धाः सम्पदः सम्पदः याः सन्ति ताः गुणलुब्धाः सन्ति गुणलोभिनः सन्ति गुणलुब्धाः सम्पदः विमृश्यकारिणं विचारं कृत्वा यः कार्यं करोति विमृश्यकारी अस्ति
विमृश्यकारिणं स्वयमेव वृणते। स्वयमेव ते ताः सम्पदः आगच्छन्ति, वृणते, प्राप्नुवन्ति। कं प्राप्नुवन्ति? विमृश्यकारिणं प्राप्नुवन्ति। सम्पदः कर्तृपदं। सम्पदः कीदृशाः सम्पदः? गुणलुब्धाः सम्पदः विमृश्यकारिणं स्वयमेव वृणुते। वृणुते इति बहुवचनं रूपम्, आत्मनेपदं। वृणुते एकवचनं, वृणुते, वृण्वाते, वृणते। एषा धातुः अत्रापि वृणते। वृणते इत्येव। वृणते, वृणुते, वृण्वाते, वृणते, वृणते बहुवचनं रूपम्, आत्मनेपदमेव। अत्र वृङ् सम्भक्तौ इति धातु। वृङ्, वृङ्, कक गग ङ, वृङ्। वृणोति विवाहं करोति इति अस्ति खलु, अर्थः सः न। एषः वृङ् कक गग ङ, वृञ् न, वृञ् न, वृङ्, वृङ्। कंठ, कंठस्थ, वृङ्, वृङ् धातुः अस्ति। रणते, भजन्ते, प्राप्नुवन्ति। अत्र बहुवचनं रूपं वृणते। वृणुते एकवचनं रूपम्। अस्तु, वृण गुणलुब्धाः, किं गुणेषु लुब्धाः, लोभिनः, गुणमेव इच्छन्ति ये। गुणलुब्धाः सम्पदः गच्छन्ति। विमृश्यकारिणं, यः विवेचनं कृत्वा सम्यक् विमृश्य कार्यं करोति, विचारं कृत्वा कार्यं करोति, विमृश्यकारी, विमृश्यकारिणं द्वितीयविभक्ति। इदानीम् अन्वयं वदामः। सहसा, वदन्तु, सहसा क्रियां न विदधीत, अविवेकः आपदां परमं पदम्, गुणलुब्धाः सम्पदः स्वयमेव विमृश्यकारिणं हि वृणुते। हि इति आरम्भेऽपि स्थापयितुं शक्नोति। यथा सहसा क्रियां न विदधीत, अविवेकः आपदां परमं पदम्, परं पदं, परं पदं, परमापदाम् अस्ति, परमं न, परम् आपदां, परमापदां, परं पदं, श्रेष्ठं स्थानं। गुणलुब्धाः हि गुणलुब्धाः सम्पदः विमृश्यकारिणं स्वयमेव वृणुते। एषः प्रसिद्धः श्लोकः। अहम् अग्रिमश्लोके अस्मि। शुचिभूषयति, अभिवर्षति त्यजामि अग्रे। प्रायः द्वित्रान् श्लोकान् इदानीं पाठयितुं शक्नोमि केवलं। अस्तु। शुचिभूषयति श्रुतं वपुः, प्रशमस्तस्य भवत्यलङ्क्रिया, प्रशमा
प्रशमाभरणं पराक्रमः सनयापादितसिद्धिभूषणः श्रुतं शुचि वपुः भूषयति शुचि श्रुतं श्रुतं नाम ज्ञानम् इत्यर्थः ज्ञानं कीदृशं ज्ञानं शुचि ज्ञानं श्रुतम् इति नपुंसकलिङ्गे अस्ति तस्मात् शुचि शुचिश्रुतं वपुः भूषयति वपुः शरीरम् अत्र वपुः षकारान्तशब्दः नपुंसकलिङ्गं तस्मात् द्वितीया विभक्तौ शुचिश्रुतं वपुः भूषयति प्रशमः तस्य अलङ्क्रिया भवति अलङ्करणयोग्यम् अलङ्क्रिया प्रशमः तस्य नाम वपुषः तस्य वपुषः प्रशमः शान्तिः क्रोधोपशान्तिः सा अलङ्क्रिया भवति भूषणं भवति अत्रापि परस्परं कारणम् अस्ति शुचिश्रुतं शुद्धं ज्ञानं यदस्ति वपुः भूषयति तस्य वपुषः प्रशमः शान्तिः अलङ्क्रिया भवति भवत्यलङ्क्रिया अस्ति किल अलङ्क्रिया भवति भूषणं भवति प्रशमाभरणं पराक्रमः तर्हि शान्तेः आभरणं पराक्रमः प्रशमाभरणं पराक्रमः प्रशमः आभरणं यस्य सः सत्यं पराक्रमः पराक्रमस्य आभरणं प्रशमः पराक्रमस्य आभरणं प्रशमः सः पराक्रमः सः भवान् विरुद्धमुक्तवान् परस्पर अस्तु शुचिश्रुतं वपुः भूषयति तस्य प्रशमः अलङ्क्रिया भवति प्रशमाभरणं प्रशमस्य आभरणं पराक्रमः पराक्रमः सः पराक्रमः नयापादितसिद्धिभूषणः नया राजनीतिः नयापादित राजनीतौ या प्राप्तव्या अस्ति सा सिद्धिः राजनीतौ या सिद्धिः प्राप्तव्या अस्ति सा सिद्धिः नयापादितसिद्धिभूषणः कः पराक्रमः राजनीति नयः इत्यत्र अत्र किरातार्जुनीये एव सर्वत्र राजनीतिशास्त्रम् अथवा नयशास्त्रम् इत्येव वदति ज्ञायते वा इदानीं पुनः अपि अन्वयं वदामि नयापादितसिद्धिभूषणः सिद्धिभूषणः कः पराक्रमः नयापादितसिद्धिभूषणः एव पराक्रमः सः अस्ति किल सः नाम अत्र पराक्रमः सिद्धिः आपादित प्राप्त नयेन आपादिता सिद्धिः
यस्य भूषणमस्ति सः पराक्रमः। प्रशमः शान्तिः। पुनः इदानीम् अन्वयं वदामि। श्रुतं शुचिश्रुतं वपुः भूषयति। तस्य प्रशमः अलङ्क्रिया भवति। तस्य नाम वपुषः। वपुषः अलङ्क्रिया प्रशमः भवति। प्रशमाभरणं पराक्रमः। सः पराक्रमः नयापादितसिद्धिभूषणः भवति। भवति इति नास्ति, अर्थः वाक्यपूरणार्थं चिन्तनीयः। अद्याहारः कर्तव्यः। ज्ञायते? अस्तु, समाप्तः वा? अस्तु, सा चिन्तयतु। तावति काले वयम् अन्यं श्लोकं पठामः। स्पृहणीयगुणैर्महात्मभिः चरिते वर्त्मनि यच्छतां मनः विधिहेतुरहेतुरागसां विनिपातोऽपि समः समुन्नतेः। स्पृहणीयगुणैः महात्मभिः चरिते वर्त्मनि यच्छतां मनः विधिहेतुः अहेतुः आगसां विनिपातः अपि समः समुन्नतेः। स्पृहणीयगुणैः महात्मभिः चरिते वर्त्मनि। ये ये महात्मानः उत्तमेन मार्गेण समीचीन मार्गेण चलितवन्तः सन्ति, तादृशमहात्मानः अपि स्पृहेयुः। स्पृहणीय महात्मभिः चरिते वर्त्मनि। ज्ञायते वा? स्पृहणीय, स्पृहणीय इच्छन्ति, स्पृहा इच्छा, इष्टे इत्यर्थः। स्पृहणीय महात्मभिः चरिते, स्पृहणीयगुणैः, स्पृहणीयगुणैः इष्टगुणैः महात्मभिः चरिते वर्त्मनि। महात्मानः येन मार्गेण गतवन्तः तेन मार्गेण चरिते वर्त्मनि मार्गे मनः यच्छतां। मनः यच्छतां लोट्लकार। मनः ददातु। ज्ञायते वा? स्पृहणीयगुणैः महात्मभिः चरिते वर्त्मनि। ये महात्मानः येन मार्गेण गतवन्तः तादृशेन एव मार्गेण गच्छतु। गन्तुं मनः ददातु। विशेषणं महात्मभिः चरिते वर्त्मनि, तत्र सप्तमी विभक्तिः अस्ति। गते मार्गे इत्यर्थः। चरिते वर्त्मनि लोट्लकारे यच्छति न यच्छति यच्छते इत्यपि स्यात्। यच्छताम् आत्मनेपदी स्यात्। अन्यथा यदा ददाति तस्य दत्ते रूपमपि अस्ति खलु, तदेव यच्छति यच्छते इति स्यात्। अन्यथा प्रयोगं न कुर्यात्। यच्छतां ददातु इत्येव। लोट् तु कर्मणि न, दीयताम् इति भवेत् न वा? अतः यच्छतां प्रयोगः। किं किम्? न अत्र क्रियापदमेव। मनः
प्रयच्छताम् इत्यर्थः। यतः विधिहेतुः अहेतुः आगसाम्। अगसां नाम अगः नाम पाप। आगसां पाप इत्यर्थः। पापानां पाप अगः अपि अस्ति आगः अपि अस्ति इति मन्ये। अथवा अत्र आगः आगस् सकारान्तशब्दः, अतः षष्ठी बहुवचनमस्ति। आगसाम् अहेतुः विधिहेतुः। आगसां पापानाम् अथवा विधिहेतुः आगसाम् अहेतुः। विधिहेतुः विधिना कृतः हेतुः कारणं। विधिहेतुः आगसां पापानाम् अहेतुः कारणं न। विधिहेतुः आगसाम् अहेतुः। विधिहेतुः अस्ति किं दैवहेतुः, दैवकारणं। तद् आगसां पापानाम् अहेतुः कारणं न। पापं कुर्मः विधिः इति वक्तुं न शक्यते। विधिहेतुः दैवकारणं यदस्ति दैवकारणं पापानाम् अहेतुः, पापानां कारणं न। वक्तुं न शक्नुमः। इदानीं भीमं वदन् अस्ति खलु, इदानीं विधिहेतुः यदस्ति अतः आगसाम् अहेतुः अस्ति, पापानां तद् कारणं न। अतः दैवहेतुः दैवकारणेन एवम् अभवत् इति तथा न चिन्तयेत्। अतः आगसाम् अहेतुः। विनिपातोऽपि समुन्नतेः समः। विनिपातः अपि अधः पतनमपि नाशः अपि समुन्नतेः समः। समुन्नतिः अभिवर्धनं वर्धनं। समानं। समुन्नतेः समानं समः। इदानीं सः किं वदन् अस्ति, भवान् येन मार्गेण महात्मानः गतवन्तः तेन मार्गेण गन्तुं मनः ददातु। अतः दैवमेव एतस्य सर्वस्य कारणम् इति न चिन्तयतु। अतः अस्माकम् अधःपतनम् अभवत्, नाशः प्राप्तः अस्माभिः, तथापि एषः समुन्नतेः समः इति चिन्तयतु। अभिवर्धनस्य अथवा वर्धनस्य समानम् इति चिन्तयतु। किमर्थम् इत्युक्ते इदानीम् एषः कुपितः अस्ति खलु, कः? भीमः। अतः भवान् एतत् सर्वं न चिन्तयतु, वयमेव कारणीभूताः, अस्माकं दैवं तथा करोति इति तथा न चिन्तयतु। अतः येन मार्गेण ज्येष्ठाः गतवन्तः तेन मार्गेण गन्तुं मनः ददातु। समुन्नतेः समः। वयं येन मार्गेण गन्तुम् इच्छामः, महात्मानः येन मार्गेण गतवन्तः तेन मार्गेण गच्छामः।
पर्याप्तम्। अतः तन्निमित्तं ओ दैवम् एवम् इति चिन्तनीयं नास्ति। कालान्तरे एव अस्माकम् इदानीम् अधःपतनं स्यात्, विनिपातः स्यात्, किन्तु सः विनिपातः समुन्नतेः समः। युधिष्ठिरस्य त्यजति एव न, किन्तु तस्य द्यूतक्रीडायां कलिः प्रविष्ट इत्यादिकं वदन्ति, तद् सा भिन्नकथा। किन्तु इदानीम् एतं भीमं सः भीमं सान्त्वयति। किमर्थमित्युक्ते सः सन्धिदूषणानि करोतु, एतत् करोतु, तत् करोतु इत्यादिकम् उक्तवान् किल। एवं वयं केवलम् एवम् उपविशामः चेत् न शक्यते, युद्धस्य एव चिन्तनं करोतु इति भीमः उक्तवान्। अतः एषः सावधानं तं वदति, भवान् चिन्तां न करोतु, वयं महात्मानः येन मार्गेण गतवन्तः तत्र गच्छामः। भीमः अपि युधिष्ठिरस्य वचनं श्रुतवान् इति वा? दोषं कृतवान्, सान्त्वनमपि सः कदापि मम दोषः इति कदापि न चिन्तितवान् युधिष्ठिरः। युधिष्ठिरः शान्तिमार्गे एव गन्तुम् इच्छति। सः तस्य मनसि कथम् अत्र तं वर्णितवान् भारवीः इत्युक्ते युधिष्ठिरः अर्जुनः मम अनुजः यथा अस्ति, दुर्योधनोऽपि मम अनुजः एव। किमर्थं तस्य पुनः दुःखं ददामि, सः 14 वर्षानन्तरं ददामि इति उक्तवान्, ददातु नाम इति चिन्तयित्वा एवं कुर्वन् अस्ति। अतः प्रायः इतोपि बहूनि पाठनीयानि सन्ति, पाठनीयाः अंशाः बहवः सन्ति, श्लोकाः अपि बहवः सन्ति, किन्तु समयाभावात् प्रायः अत्र एव समापनं क्रियते इति चिन्तयामि। यतः अग्रे अपि सः वदति, यद्यपि लक्ष्मी चञ्चला अस्ति, तां लक्ष्मीम् एकत्र बहुकालं वयम् अत्रैव तिष्ठतु इति बद्ध्वा अपि स्थापयितुं न शक्नुमः। सा यथा मेघाः चञ्चलाः सन्ति तद्वतेव लक्ष्मी अपि चञ्चला अस्ति। अतः चिन्तां न करोतु। सा लक्ष्मी अपि दुर्योधने तत्रापि सः उत्तमगुणी न, सः एतत् सर्वमपि नाटकरूपेण इतोपि मयि उत्तमगुणाः सन्ति इति प्रदर्शयन् अस्ति। अतः सा लक्ष्मीः अपि तस्मिन् दुर्योधने बहुकालं न तिष्ठति, चिन्तां न करोतु। अस्माकमपि एकः कालः भवति, वयं पुनः पुनः सर्वेषां राज्ञां मध्ये पुनः पुनः यथा विघटनं स्यात् तथा किञ्चित् प्रयत्नं कुर्मः। यादवाः सन्ति, यद्यपि यादवाः तेषां गणे सन्ति, तथापि अस्माकम् उपकारम् एव कुर्वन्ति। इदानीमपि यादवानां पाण्डवाः इत्युक्ते अत्यन्तं प्रियाः, अतः पाण्डवानां पक्षे ते उपकारं कुर्वन्ति एव इत्यादिम् उक्त्वा सः इत्यादि उक्त्वा समापनं करोति, सान्त्वनं करोति। तावति काले व्यासः उपस्थितः भवति। अतः व्यासस्य पुरतः पुनः कोपं कर्तुं न शक्नोति भीमः। इदानीं व्यासम् अत्यन्तं भक्त्या श्रद्धया सः प्रणमति एव। तावति काले तस्य कोपः अपगच्छति। तस्य अनन्तरं सः व्यासः वदति, इदानीमेव युद्धार्थं सज्जताकरणं समीचीनं न। किमर्थम् इत्युक्ते अस्त्राणां सङ्ग्रहः करणीयः। यद्यपि इदानीं भवन्तः 5 जनाः सन्ति, 5 जनाः अपि भिन्नभिन्नमार्गेण अस्त्राणि
भवतां शक्तिं सर्वमपि सम्पादयन्तु प्रथमं, तदनन्तरं युद्धं निश्चितम् इति तु सत्यमेव। अतः युद्धार्थं यानि साधनानि अपेक्षितानि तानि साधनानि प्रथमं सङ्गृह्णन्तु इति व्यासः अत्यन्तं समाधानकरवचनानि उक्त्वा सः सान्त्वयति। त्वरया किमपि न कर्तव्यं, न क्रियाम्। अस्तु, अत्र एव सः किरातार्जुनीये भवन्तः अग्रे पठन्तु। सः श्लोक इत्युक्ते एकाक्षरं केवलम् एकेन अक्षरेण एव श्लोकं रचितवान्। एकाक्षरी इति उच्यते। द्व्यक्षरी नाम अक्षरद्वयम् एव स्वीकृत्य सः श्लोकं रचितवान्। वस्तुतः अस्मिन् अवसरे तस्य भारवेः वर्णनं दर्शयितुं वयं समयाभावात् न शक्ताः, कृपया क्षम्यन्तु। धन्यवादः। वयं सर्वे तृप्ताः एव। अद्य अस्माकम् एतत् सुमधुरं सत्रं समाप्तं। सम्मिश्राः भावनाः सन्ति। कीदृशः अनुभवः अनुभूतः सर्वाभिः, काः भावनाः सन्ति शृण्मः। सर्वप्रथमम् आह्वयामि चन्दावर्कर् शीतला भगिनीम्। शिबिरस्य अनुभवं कथम् इति उक्त्वा तिष्ठामि। अल्पमेव वदामि। एतानि 3 दिनानि कथं व्यतीतानि न जानीमः एव। वयं सर्वाः गुरुवर्येण प्रेरिताः सन्तः अत्र आगम्य संस्कृतकाव्यस्य पीयूषं पीतवत्यः। एतौ दम्पती यद्यपि पुनः पुनः आहूतौ तथापि वक्रितग्रीवादर्शनं न दत्तवन्तौ। विश्वासमहोदयस्य कथाविवरणं तादृशमासीत् येन भोजराजा कालिदासः च अस्माकं कृते प्रत्यक्षीभूतौ इव। किरातार्जुनीये किञ्चित् क्लिष्टता अनुभूता, परन्तु अत्रापि शान्तला भगिनी विश्वासमहोदयः च सरलतया अस्मान् तारितवन्तौ। अतः भूकुण्डस्य युक्तिं स्वीकृत्य अहं वदामि, शरच्चन्द्रः यथा प्रकाशं ददाति, शान्तला अपि तारावत् द्योतयति। शिक्षकः विश्वासः सम्यक् बोधयति, शीतला छात्राहं पाठौ ज्ञातवती। शिबिरस्य अनुभवः अतीव सुखदायी आसीत्। एतत् मम शिबिरार्थिन्याः 4थवारम् अस्ति। प्रतिवारं काव्ये आसक्तिः वर्धिता। संस्कृतग्रन्थस्य संस्कृतभाषया एव बोधनम्। एतस्य अधुना मयि रुचिः न केवल जायते, अपि तु स्थिरा भवति। अतः अहम् इच्छामि यत् यदा यदा वयं विश्वासमहोदयं च शान्तला भगिनीं च आकारयिष्यामः, तदा तदा तौ आमन्त्रणं स्वीकृत्य आगच्छेताम्। मम अल्पभाषणम् अधुना समापयामि। सर्वेभ्यः मम नमस्कारः। शोभनं शीतला भगिनी, सर्वाभिः विचाराः भवत्या प्रकटिता। अधुना आह्वयामि कापनाडक अर्चना भगिनीम्। ओम श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। नमो नमः। प्रथमतः श्री गुरुचरणकमलयोः मम धन्यवादान् अर्पयामि। अस्मिन् पवित्रक्षेत्रे दिनत्रयस्य संस्कृतशिबिरे
अस्माभिः स्तरवर्धनाय ज्ञानवर्धनाय च सुवर्ण अवकाशः प्राप्तः। संस्कृतज्ञः डॉक्टर विश्वास महोदयः तथा संस्कृतभाषापरिणीता डॉक्टर शान्तला महोदया अत्र आगत्य अस्मान् सर्वान् रसपूर्णतया पाठितवन्तौ। अस्मिन् बोधनवर्गे वयं सर्वे द्वापरयुगं भोजराजस्य ऐतिहासिकप्रपञ्चं च प्राप्तवन्तः किल? अतः वयम् अग्रिमसंस्कृतबोधनवर्गस्य प्रतीक्षां कुर्मः। एवं प्रसन्नोऽस्तु गुरुः सर्वदा इति प्रार्थयित्वा समापयामि। धन्यवादाः प्रिये। अधुना अर्चना भगिनीं सौनाळ अर्चना भगिनीम् आह्वयामि। श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। श्लोकैः मम अभिव्यक्तिः। यस्य संस्कृतपाण्डित्यं प्रसिद्धं जगति भृशं तस्य त्वागमने सत्यम् अस्माकं स्तरवर्धनं। कथं स्तौमि महाभागं विश्वासं तं महोदयं। स्वयं यशब्दभण्डारो मद्वर्णाश्च तु न क्षमाः। पुनः एकवारं वा। यस्य संस्कृतपाण्डित्यं प्रसिद्धं जगति भृशं तस्य त्वागमने सत्यम् अस्माकं स्तरवर्धनं। कथं स्तौमि महाभागं विश्वासं तं महोदयं। स्वयं यशब्दभण्डारो मद्वर्णाश्च तु न क्षमाः। यस्याः पतिव्रतायाः वयं स्नेहे तु मज्जिताः तस्याः प्रेरणया नित्यं वयं सम्भाषणे रताः। पुनः एकवारं। यस्याः पतिव्रतायाः वयं स्नेहे तु मज्जिताः तस्याः प्रेरणया नित्यं वयं सम्भाषणे रताः। शान्तलान्तु कथं स्तौमि नमस्कारोमि केवलः। अस्मदीयप्रयत्नेन भवेत्तयोः प्रसन्नता। साधु। अत्यन्तं सुन्दररीत्या अर्चनया तस्याः भावनाः प्रकटिताः। अस्माभिः एषः सत्रं तु अतीव आनन्देन व्यतीतं। सुमधुरः कालः जातः सम्पन्नः। एषः अवसरः पुनः पुनः लभेत् इति इच्छां करोमि। नैके धन्यवादाः। अधुना अहं हळदीपुर सुजाता भगिनीम् आह्वयामि धन्यवादप्रदर्शनार्थम्। श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। मज्जन्म जन्म साफल्यम् अहो जातम् अयत्नतः तदङ्घ्री यदङ्घ्रीरेणु संस्पर्शात् तमानन्दम् अहं भजे। गुरुवर्यान् अनुस्मृत्य धन्यवादप्रदर्शनं करोमि इदानीम्। एका भगवत्पादशङ्कराचार्याणाम् एका कथा स्मर्यते मया। यदा भगवत्पादानाम् अम्बा स्नातुं पूर्णानदीं गन्तुं न शक्नुवती तदा पादैः स्वयं सा नदी गृहं समीपम् आनीता आसीत्। तथैव अस्माकं गुरुवर्यैः कृतम्। एषा सुधास्यन्दिनी संस्कृतभाषा अस्माकं समीपम् आनीता अस्ति। मङ्गलूरुतः ते स्वयं
अत्र कार्लाग्रामे आगच्छन्ति अस्माकं कृते, तस्य पूर्णलाभः अस्माभिः स्वीकर्तव्यः। इदानीं वहन्ती अस्ति एषा संस्कृततरङ्गिणी। वयं सर्वे अस्माकं कुम्भं पूर्णं पूरयामः। तेन जलेन सर्वे लाभवन्तः भवेत्, अन्ये छात्राः अपि लाभान्विताः भवेयुः। तर्हि एतत् अस्माभिः कर्तव्यं। पठनं अनन्तरं पाठनमपि अस्माभिः कर्तव्यं। यदि एकः दीपः ज्वलति, अन्यान् दीपामपि ज्वालयन्तुं शक्नोति। तदेव अस्माभिः कर्तव्यम् इदानीं। अनेके धन्यवादाः विश्वासमहोदयः, शान्तला भगिनी। तदनन्तरं गुरुवर्याणां तु कार्यमस्ति एव। विश्वासमहोदयानामपि धन्यवादः। श्री ट्रस्ट् तथा कार्ला दुर्गा परमेश्वरी ट्रस्ट्, तेषां तु महत् सहकार्यम् आसीत्। तेषां सहकार्यं विना तु किमपि कर्तुं न शक्यं। तयोः व्यवस्थापकानां प्रति अहं धन्यवादप्रदर्शनं करोमि। तदनन्तरम् अनुश्रवस्, ये जनाः चित्रीकरणं कुर्वन्ति सत्राणां, तेषां प्रति अपि अहं धन्यवादप्रदर्शनं करोमि। किन्तु श्रोतारं विना किमपि शक्यं नास्ति। यत्र श्रोतारः न सन्ति तत्र वक्ता किं कर्तुं शक्नोति। अतः श्रोतारं सर्वछात्राणामपि अहं छात्राणां प्रति अपि अहं धन्यवादप्रदर्शनं करोमि। धन्यवादः। शान्तला भगिनी, कृपया अस्माकं कृते किमपि वदतु। श्रद्धया गुरुचरणान् पुनः पुनः प्रणमामि। अहं कां श्लाघे अत्र उपविष्टाः भवत्यः सन्ति। काम् अपि श्लाघितुम् अपि न शक्नोमि, अथवा वर्णयितुमपि न शक्नोमि। यतः अहं संस्कृतभारत्यां प्रायः 22 वर्षाणि यावत् कार्यं कृतवती। इदानीमपि कार्यं कुर्वती एव अस्मि। एतद् सर्वम् अपि भगवतः अनुग्रहेण एव प्रचलति। तं विना प्रायः प्रपञ्चे किमपि न सिद्ध्यति। तथापि तन्मध्ये अपि अहं यदा तत्र शिरालीमठम् आगतवती, तदा वस्तुतः मम पतिः, यद्यपि मम विरामः न आसीत्, अहं विद्यालये कार्यं करोमि, विरामः न आसीत्, पतिः उक्तवान्, न कथमपि विरामं कल्पयतु, आगच्छतु इति उक्तवान्। यद्यपि पूर्वम् अहं मठम् आगतवती आसं, बहुवर्षपूर्वं, तदनन्तरं प्रायः तत्र अहं न गतवती। किन्तु गुरूणां दर्शनं करणीयम् एव इति पुनः पुनः इच्छा मयि आसीदेव। तथापि कश्चन कालः अपेक्षितः आसीत्। अस्तु इति कथमपि अहं मम विरामं स्वीकृत्य तत्र आगतवती। यदा तत्र आगतवती, भवतीनां स्नेहैः अहं वस्तुतः आकृष्टा आसम्। भवतां प्रीतिः तथा आसीत्। तस्मात् तत्रैव कार्ला मध्येपि एवं वर्गः भवतु इति यदा भगिन्या उक्तं, मया वस्तुतः वक्तव्यं चेत् प्रथमवारम् अहम् अस्तु इति उक्तवती। मया कार्ला गन्तव्यं, यतः कदाचित् अहं नलिनी मञ्जेश्वरी इति भवतां मठे अस्ति, तस्याः मुखात् श्रुतवती आसं। कार्ला इति स्थानम् अत्यन्तं मनोहरमस्ति, सुन्दरमस्ति। न केवलं सुन्दरं, शक्तिक्षेत्रमस्ति। तत्र काचित् शक्तिः
शक्तिः अस्ति, सिद्धिः अस्ति, भवत्या जीवने एकवारं तत्र गन्तव्यम् इति सा कदाचित् उक्तवती आसीत्। यदा कार्ला इति श्रुतं प्रथमं मया गन्तव्यमेव इति निर्णयः कृतः। तदा अहं पतिम् उक्तवती 3 दिनानि तत्र गच्छामि इति। पतिः मां पुनः पुनः पृष्टवान्, भवती 3 दिनानि समयं ददाति वा, 3 दिनानि आगच्छति वा, निश्चयेन वा इति पुनः पुनः पृष्टवान्। तदा सत्यं निश्चयेन गच्छामि इति निर्णयं कृतवती। प्रायः सः गुरूणाम् अनुग्रहः एव आसीत्। तस्मात् कारणात् एव अहम् एकं निर्णयं कृतवती। निर्णयानन्तरम् अत्र आगमनमपि साध्यम् अभवत्। अत्र आगमनानन्तरं मम याः भावनाः आसन् ताः सर्वाः भावनाः विशेषतया विपरीततां गताः। कारणम् अहं चिन्तितवती किरातार्जुनीयं पाठयामि, तत् क्लिष्टम् इति अहं जानामि, किन्तु मम कश्चन स्वभावः, यदि क्लिष्टम् अस्ति तर्हि सरलं कर्तुं शक्यते वा न वा इति किञ्चित् परीक्षा करणीया, प्रयत्नः अपि करणीयः। तर्हि प्रयत्नः यदि अस्ति सिद्ध्यति एव। तर्हि प्रयोगपशवः के भवन्तु इति चेत् भवत्यः सन्ति एव। यथा अहं मठे दृष्टवती एकैकस्याः प्रतिभां। यद्यपि सम्भाषणम् अधिकं न कुर्वन्ति, वयम् अधिकं सम्भाषणं कुर्मः, अस्माकं ज्ञानं तावद् नास्ति, किन्तु भवतीषु एकैकस्याम् अपि तावती प्रतिभा अस्ति, तावत् पाण्डित्यमस्ति, कौशलमस्ति। तद् अहं जानामि स्म। अहं मठे तद् दृष्टवती आसम्। तस्मात् एषा अपि परीक्षा, किरातार्जुनीयस्य पाठकरणम्, एषा मम परीक्षा अस्ति। अहं परीक्षायां निश्चयेन प्रयत्नं कृत्वा उत्तीर्णा भविष्यामि एव इति निर्णयं कृतवती। अत्र सफलताम् अपि किञ्चित् मात्रं प्राप्तवती। तत्रापि विशेषतया अहम् अस्मिन् वर्गे प्रायः गत 25 वर्षेषु अहं महिलानां पाठम् अपि कृतवती। तथापि इदं प्रथमतया अहं भवतीनां स्नेहेन, प्रीत्या, आदरेण अहं निश्चयेन आकृष्टा अस्मि। अहं यदि अग्रे भगवान् गुरवः ये शक्तिं, प्रतिभाम् एवम् अवसरं यच्छन्ति, पुनः अहं कार्यकर्त्रीरूपेण, पाठनम् इति स्वीकृत्य न, कार्यकर्त्रीरूपेण सेवां कर्तुं मठं पुनः पुनः आगच्छेयम् इति उक्त्वा अहं विरमामि। धन्यवादः। भगिनी, कीदृशं भावविभोरं भाषणं भवत्याः। शान्तला भगिनी किमर्थं प्रेमास्पदा इति सर्वं जानन्ति अधुना। नैके धन्यवादाः। अधुना विश्वासमहोदय कृपया। परमपूज्यानां गुरुचरणानां चरणकमलयोः प्रणामान् समर्प्य कानिचिदेव वचनानि वदामि। महान् सन्तोषः, भवत्यः सर्वाः वर्गमागत्य किञ्चित् ज्ञातवत्यः, अस्मत्तः किञ्चित् प्राप्तवत्यः इति भवत्यः उक्तवत्यः। किन्तु अहं सर्वदापि वदामि, मम हृद्गतः अभिप्रायः एषः अस्ति। पाठनेन छात्रः पाठयितुः उपकारं करोति। निश्चितरूपेण अपि कस्यामपि अवस्थायां भवतु, कस्मिन्नपि स्तरे भवतु, पुनः पुनः पठितुं छात्राः लभ्यन्ते चेत् तद् शिक्षकस्य पुण्यं। तत्रापि जिज्ञासवः छात्राः लभ्यन्ते इति चेत् शिक्षकस्य निश्चितरूपेणापि तद् महत् पुण्यं। तदा एव तस्य ज्ञानं वर्धते। वयं
इदानीं लोके पश्यामः, भवतां मध्येपि केचन शिक्षकाः आसन् स्युः कदाचित्। भाषाशिक्षकाः प्रथमवारं यदा उद्योगं प्रविशति, टेक्स्ट् बुक् यदस्ति तस्य पाठनार्थं सः प्रथमवर्षे कञ्चित् प्रयत्नं करोति। प्रथमवर्षे सः तदर्थं नोट्स् सज्जीकरोति, सर्वं करोति। द्वितीयवर्षतः सर्वं रिपिटिशन्, केवलं तदेव, पुनः तस्य प्रयत्नः न भवत्येव। संस्कृतक्षेत्रे वयं साक्षात् अनुभवं प्राप्नुमः। संस्कृतशिक्षकाः स्वविद्यालये यद् टेक्स्ट् बुक् अस्ति तद्विहाय अन्यत् पुस्तकं न पठति एव। बहुत्र समग्रदेशे अस्माकं अनुभवः एषः अस्ति। वयमपि तादृशाः एव। किन्तु कदा पठनीयं भवति इति चेत् श्रोतारः भवन्ति, अन्यत् किञ्चित् पाठयतु इति अपेक्षां कुर्वन्ति। यदा किञ्चित् पाठनीयं भवति तदा अस्माभिरपि किञ्चित् द्रष्टव्यं भवति। एतेन कारणेन गतेषु वर्षेषु केषाञ्चित् ग्रन्थानां पुनः पुनः अवलोकनस्य अवसरः मया प्राप्तः अस्ति। रघुवंशबोधनवर्गः इदं प्रथमतया गुरूणाम् आश्रये शिरालिमठे कृतः अस्ति। अनन्तरं सः एव वर्गः देशे 3 स्थानेषु कृतः अभवत्। तेन छात्राणां कियान् उपकारः अभवत् अहं न जानाम्येव, मम तात्पर्यमपि नास्ति तत्र। सत्यं वक्तव्यं चेत् बहवः अंशाः मया गृहीताः अभवन्। एवमेव नूतनं ग्रन्थं द्रष्टुं कञ्चन अवसरं भवादृशाः कल्पयन्ति। एतत् मम भाग्यमस्ति। अस्मिन् वर्गे यथा शान्तला उक्तवती, किञ्चित् यदा उक्तवान् प्रथमवर्गे तस्याः तावान् समयः नासीत् आगमनसमये, तर्हि अपि आगतवती सा, अत्यन्तं सन्तोषेण भागं गृहीतवती। सा अपि अहमपि अत्यन्तं लाभान्वितौ जातौ स्वः एतस्मात् वर्गात्। अतः विशेषतया गुरुचरणानां कृते, भवतीनां सर्वासां कृते आवयोः पक्षतः धन्यवादान् समर्पयामः। मान्य शिरीषमहोदयोपि तस्य विषये एकमेव वाक्यं मया वक्तव्यमस्ति। सः निरन्तरम् अध्ययनशीलः, सर्वदा किमपि अध्ययनं कुर्वन् भवति। इदानीमपि तस्य यावन्ति कार्याणि सन्तु नाम सा प्रतिदिनं पृष्ठं यावत् मराठीभाषातः संस्कृतेन अनुवादं करोति। एतावता प्रायशः सहस्राधिकपृष्ठानाम् अनुवादं कृतवान् भवति सः। यदा यदा अहं मिलामि सः मध्ये मध्ये किञ्चित् पीडयत्येव, महोदय भवतः किञ्चित् समयः अस्ति वा, यावान् समयः अस्ति तावत् मां किञ्चित् पाठयतु। किमर्थं वदामि इत्युक्ते तस्य तादृशी जिज्ञासा अस्ति। एषः वर्गः भवति इति यदा वार्तां श्रुतवान्, सः तस्य टैट् शेड्यूल् मध्ये एतदर्थं दिनत्रयं रक्षित्वा सः आगतवान् अस्ति। अतः तस्य अध्ययनश्रद्धा अवश्यं श्लाघनीया एव अस्ति। सः अपि वर्गे आसीत्, एतदस्माकं सौभाग्यं। पुनरपि अहं गुरुचरणान् अभिवन्द्य विरमामि। यद्यपि एतं वर्गं प्रति आगमनविषये व्यवस्थासम्बन्धे मया कश्चन दोषः कृतः आसीत् अव्यवस्थाकारणतः, तदर्थमपि अहं क्षमां प्रार्थयामि। समयस्य अड्जस्ट्मेण्टिङ्ग् दृष्ट्या किञ्चित् क्लेशः अनुभूतः अभवत्, तथापि अहं क्षमां सम्प्रार्थ्य विरमामि। पुनरपि एतादृशवर्गं कर्तुम् अवसरः प्राप्यतामिति गुरून् निवेद्य अहं विरमामि। नमो नमः। विश्वासमहोदयस्य विनयपूर्णं भाषणं श्रुत्वा तु वयं सर्वे धन्याः। भवान् अस्माकं कृते अत्यन्तम् आदरास्पदम् एव। वयं सर्वे वेडस्गांव्कर् शिरीषमहोदयं प्रथमवारं मिलामः, किन्तु अत्र आगत्य किमपि वदतु न वा? एकमेव बिन्दुमहं वक्तुकामः। यदा सुजाता भगिनी
माम् अत्र आगन्तुम् अनुमतिं दत्तवती। अहं मन्ये गुरुचरणानाम् एषः मयि महान् अनुग्रहः एव। यथा शान्तला भगिनी उक्तवती, यद्यपि तयोः विषये तत् सत्यं नास्ति, मम विषये तत् सत्यमेव, यत् केवलं स्वल्पं सम्भाषणम् अहं करोमि। ज्ञानम् अत्र एतादृशेषु वर्गेषु अहं किञ्चित् वा ज्ञानं प्राप्नोमि। तदर्थम् अहं भवती सर्वासाम् अथवा गुरुचरणानामपि अहम् एते उपकारः इति मन्ये। विश्वासमहोदयः तु अन्येषां परमाणु इव गुणं पर्वतीकृत्य पश्यति। अतः भवन्तः तथा न मन्यन्तां। वास्तवम् अहं तु संस्कृतछात्राः एव। महान् आनन्दः जातः अत्र दिनत्रयं भवतां सर्वैः सह अत्र निवासः जातः, संस्कृतस्य अध्ययनं जातम्। अत्र एषा तपोभूमि, अतः अत्र निवासः जातः इति मयि महान् उपकारः अनुग्रहः एव इति अहं मन्ये। अहं प्रार्थये एतादृशान् वर्गान् भवन्तः पुनः पुनः आयोजयन्तु, पुनः पुनः मामपि भवती अनुमतिं ददातु। नमो नमः। धन्यवादः। मया किमपि अधिकं न वक्तव्यं, किन्तु अस्मिन् पुण्यक्षेत्रे गुरुक्षेत्रे एषः अनुभवः तु अतीव सुन्दरः आसीत्। पुनः पुनः लभेत् इति प्रार्थना। अधुना कृतज्ञतया चित्रापुर गिर्वाणप्रतिष्ठया दत्तं, प्रीत्या दत्तं मानधनम् अस्माकं ज्येष्ठा भगिनी हिरेबेट सुमन भगिनी ददाति। कृपया स्वीकुर्वन्तु। सत्रं तु समाप्तं, किन्तु मम मनसि एकः एव सम्भ्रमः अस्ति। सर्वे तृप्ताः वा अतृप्ताः? सम्मिश्रः भावनाः। आम् अवश्यम्। अधुना सभा समाप्तप्रार्थनां कृत्वा विरामः। नन्दन्तु साधका सर्वे विनश्यन्तु विदूषकाः, अवस्था शाम्भवी मेस्तु प्रसन्नोऽस्तु गुरुः सदा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। धन्यवादः। सामान्यतः चटुलः शिष्यः अस्ति चेत् बुद्धिमान् शिष्यः एव, किञ्चित् चटुलः अस्ति, सः किञ्चित् चेष्टाम् अधिकं करोति इति अस्ति चेदपि गुरुः सामान्यतः तस्मिन् प्रीतिं ददाति एव, तस्मै प्रीतिं ददाति, अधिकां प्रीतिम् अपि कदाचित् ददाति। अतः गुरुचरणाः अहम् इदानीं यां सूचनां ददामि तत्र निश्चयेन अनुमतिं यच्छन्ति अथवा दीयताम् इति सम्प्रार्थ्य अहम् इदं वदामि। सर्वैः सह अहमेकं भावचित्रम् इच्छामि। कृपया अत्र
स्वामिनां सन्निधौ एव एकं चित्रं समूहचित्रम्